वन्दे देव उमापतिं सुरगुरुं वन्दे जगत्कारणं वन्दे वन्यभूषणं मृगधरं वन्दे पशूनां पतिं वन्दे सूर्यशङ्खवहनिनयनं वन्दे मुकुन्दप्रियं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करम् सौराष्ट्रे सोमनाथं च श्रीशैले मल्लिकार्जुनम् उज्जैन्यां महाकालम् ओङ्कारं ममलेश्वरं परल्यां वेदनाथं च डाकिन्यां भीमशङ्करं हेतुवन्दे तुलावेशं नागेशं दारुकावने वाराणस्यां तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं उष्मेशं च शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातः वटे नरः दत्तजन्मकृतं पापं स्मरेण विनश्यति विस्मरेण विष्णुः पार्वतीं